जटाजूटसमायुक्ताम् अर्धेन्दुकृतशेखराम् लोचनत्रयसंयुक्ताम् पूर्णेन्दुसदृशाननाम् अतसी पुष्पवर्णाभां सुप्रतिष्ठां सुलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषितां सुचारुदर्शनं तद्वत्विनुन्नतपयोधरां त्रिभङ्गस्थानसंस्थानां महिषासुरमर्दिनीं मृणालयकसंस्पर्श दशबाहु समन्वितां त्रिशूलं दक्षिणे ध्येयं खड्गं चक्रं प्रमादथ तीक्ष्णबाणं तथा शक्तिं दक्षिणेषु विचिन्तयेत् खेटकं पूर्णचापं च पाशमेङ्कुशमेव च घण्टां वा परशुं वापि वामतत्सन्निवेशयेत् अधस्तां महिषं तद्वद्दिशिरस्कं प्रदर्शयेत् शिरोश्चेदुद्भवं तद्वद्दानवं खड्गपाणिनं हृदि शूलेन निर्भिन्नं निर्यतन्त्रविभूषितं रक्तरक्तीकृताङ्गं च रक्तविस्फुरितेक्षणं वेष्टितं नागपाशेन भ्रूकुटिभीषणाननम् सपाशवामहस्तेन धृतकेशं च दुर्गयं वमद्रुधिरवक्त्रं च दिव्यसिंहं प्रदर्शयेत् दिव्यस्तु दक्षिणं पादं समं सिंहोपरि स्थितं किञ्चिदूर्ध्वं तथा वामम् अङ्गुष्ठं महिषोपरि स्तूयमानं च तद्रूपममरैः सन्निवेशयेत् उग्रचण्डा प्रचण्डा च चण्डनायिका चण्डवती चैव चण्डरूपापि चण्डिका अष्टविशक्तिभिष्टाभिः सततं परिवेष्टितां चिन्तये जगतां धात्रीं धर्मकामार्थमोक्षदाम्